ॐ अथ श्री आञ्जनेय कवचम्। अस्य श्री हनुमत्कवचस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः, गायत्री छन्दः, श्री हनुमान् परमात्मा देवता, मारुतात्मज इति बीजम्, अञ्जनासूनुरिति शक्तिः, श्रीरामदूत इति कीलकम्, मम मनसाभीष्टसिद्ध्यर्थे जपे विनियोगः। श्रीरामचन्द्र उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः, प्रतीच्याम् पातु रक्षोघ्नः सौम्याम् सागरतारणः, ऊर्ध्वम् मे केसरी पातु विष्णुभक्तस्तु मे ह्यधः, लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम्, सुग्रीवसचिवः पातु मस्तके वायुनन्दनः, फालम् पातु महावीरः भ्रुवोर्मध्ये निरन्तरम्, नेत्रे छायापहारी च पातु माम् प्लवगेश्वरः, कपोलौ कर्णमूले तु पातु मे रामकिङ्करः, नासायामञ्जनासूनुः पातु वक्त्रम् हरीश्वरः, पातु कण्ठम् च दैत्यारिस्कन्धौ पातु सुरार्चितः, भुजौ पातु महातेजा करौ तु चरणायुधः, नखान्नखायुधः पातु कुक्षौ पातु कपीश्वरः, वक्षौ मुद्रापहारी च पातु पार्श्वे महाभुजः, सीताशोकप्रहर्ता च स्तनौ पातु निरन्तरम्, लङ्काभयङ्करः पातु पृष्ठदेशे निरन्तरम्, नाभिम् श्रीरामचन्द्रो मे कटिम् पातु समीरजः, गुह्यम् पातु महाप्राज्ञः सखिनी च शिवप्रियः, ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः, जङ्घे पातु कपिश्रेष्ठः गुल्फम् पातु महाबलः, अचलोद्धारकः पातु पादौ भास्करसन्निभः, अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलीः सदा, सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवान्, हनूमत्कवचम् यस्तु पठेत् विद्वान् विचक्षणः, स एव पुरुषश्रेष्ठः भुक्तिम् मुक्तिम् च विन्दते, त्रिकालमेककालम् वा पठेन्मासत्रयम् नरः, सर्वान् रिपून् क्षणाज्जित्वा सपुमान् श्रियमाप्नुयात्, अर्धरात्रौ जले स्थित्वा सप्तवारम् पठेद्यदि, क्षयापस्मारकुष्ठादितापत्रयनिवारणम्, अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान्, अचलाम् श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्, सर्वरोगाः क्षयम् यान्ति सर्वसिद्धिप्रदायकम्, यः करे धारयेन्नित्यम् रामरक्षासमन्वितम्, रामरक्षाम् पठेद्यस्तु हनूमत्कवचम् विना, अरण्ये रुदितम् तेन स्तोत्रपाठम् च निष्फलम्, सर्वदुःखभयम् नास्ति सर्वत्र विजयी भवेत्, अहोरात्रम् पठेद्यस्तु शुचिः प्रयतमानसः, मुच्यते नात्र सन्देहः कारागृहगतो नरः, पापोपपादकान् मर्त्यः मुच्यते नात्र संशयः। यो वारम् निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितः, वैदेही घनशोकतापहरणो वैकुण्ठभक्तिप्रियः, अक्षघ्नोज्झितराक्षसेश्वर महादर्पापहारीणः, सोऽयम् वानरपुङ्गवोऽवतु सदा त्वस्मान् समीरात्मजः। ॐ ॐ सर्वकल्याणदातारम् सर्वापद्घनवारकम् अपारकरुणामूर्तिम् आञ्जनेयम् नमाम्यहम्, अञ्जनागर्भसम्भूतम् कुमारम् ब्रह्मचारिणम् दुष्टग्रहविनाशम् तम् हनूमन्तमुपास्महे, रामदूतमहाधीररुद्रवीर्यसमुद्भव, अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते, बुद्धिर्बलम् यशोधैर्यम् निर्भयत्वमरोगता, अजाड्यम् वाक्पटुत्वम् च हनूमत्स्मरणाद्भवेत्, अञ्जनानन्दनम् वीरम् जानकीशोकनाशनम्, कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम्, मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम्, वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि, उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः, आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम्। असाध्यसाधकस्वामिन् असाध्यम् तव किम् वद रामदूत कृपा सिन्धो मत्कार्यम् साधय प्रभो। ॐ अथ श्रीहनूमदष्टकम्। वैशाखमासकृष्णायाम् दशमी मन्दवासरे पूर्वभाद्रासु जाताय मङ्गलम् श्रीहनूमते। गुरुकौरसपूर्णाय फलापूपप्रियाय च तातामाणिक्यहस्ताय मङ्गलम् श्रीहनूमते। सुवर्चलागलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलम् श्रीहनूमते। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलम् श्रीहनूमते। भक्तरक्षणशीलाय जानकीशोकहारिणे जगत्पावकनेत्राय मङ्गलम् श्रीहनूमते। पम्पातीरविहाराय सौमित्रिप्राणदायिने सृष्टिकारणभूताय मङ्गलम् श्रीहनूमते। रम्भावनविहाराय सुगत्मातटवासिने सर्वलोकैककण्ठाय मङ्गलम् श्रीहनूमते। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलम् श्रीहनूमते। ॐ प्रपन्नाङ्गरागम् प्रभाकाञ्चनाङ्गम् जगद्भीतिशौर्यम् तुषाराद्रिधैर्यम् तृणीभूतहेतिम् रणोद्यद्विभूतिम् भजे वायुपुत्रम् पवित्राप्तमित्रम्। भजे रामरम्भावनी नित्यवासम् भजे बालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततम् रामभूपालदासम्। भजे लक्ष्मणप्राणरक्षाधिदक्षम् भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षम् भजे रामनामादिसम्प्राप्तरक्षम्। करालाट्टहासम् क्षितिक्षिप्तपादम् घनभ्रान्तभृङ्गम् कटिस्थोरुजङ्गम् वियद्व्याप्तकेशम् भुजाश्लेषिताश्मम् जयश्रीसमेतम् भजे रामदूतम्। चलद्वालघातभ्रमच्चक्रवाहम् कटोराट्टहासप्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकम् भजे चाञ्जनेयम् प्रभुम् वज्रकायम्। रणे भीषणे मेघनादे सनादे सरोषम् समारोप्य शिलावृष्टिमुग्राम् खगानाम् घनानाम् सुराणाम् च मार्गे नटन्तम् महान्तम् हनूमन्तमीडे। कनद्रत्नजम्भारिदम्भोळितारा कनद्रन्तनिर्धूतकालोऽग्रदन्तम् पदाघातभीताब्धिभूताधिवासम् रणक्षोणिताक्षम् भजे पिङ्गळाक्षम्। महाग्राहपीडाम् महोत्पातपीडाम् महारोगपीडाम् महातीव्रपीडाम् हरन्त्याशु ते पादपद्मानुरक्ता नमस्ते कपिश्रेष्ठ रामप्रियाय। सुधासिन्धुमुल्लङ्घ्य नागप्रदीप्ताः सुधाचौषधीस्था प्रगुप्तप्रभावाः क्षणे द्रोणशैलस्य पृष्ठे प्ररूढाः त्वया वायुसूनोऽखिलानीयदग्धाः। समुद्रम् तरङ्गातिरौद्रम् विनिद्रम् विलङ्घ्योरुजङ्गास्तुतो मर्त्यसङ्घैः निरातङ्कमाविश्य लङ्काम् विशङ्को भवानेव सीतातिशोकापहारी। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वम् निजम् राघवस्य कथम् ज्ञायते मादृशैर्नित्यमेव प्रसीद प्रभो मारुते ते नमस्ते। नमस्ते महासत्त्वभागाय तुभ्यम् नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते पराभूतसूर्याय तुभ्यम् नमस्ते कृतामर्त्यकार्याय तुभ्यम्। नमस्ते सदा ब्रह्मचर्याय तुभ्यम् नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यम् नमस्ते सदा रामभक्ताय तुभ्यम्। हनूमद्भुजङ्गप्रयातम् प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽपि मर्त्यः पठन् भक्तियुक्तः प्रमुक्ताघजालः नमः सर्वदा रामभक्तिम् प्रयाति।